आरम्भः अस्ति इति विद्यावती भगिनी प्रारम्भं करोति वा? आं भगिनि। गजाननं भूतगणादिसेवितं कपित्थजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं नमामि विघ्नेश्वरपादपङ्कजम्। नमो नमः सर्वेभ्यः। शुभमध्याह्नं। मम नाम विद्या जोशी। अद्य गत एकमासात् प्रचलितं नित्यसंस्कृतकक्षायाः समारोपसमारम्भः अस्ति। समारोपसमारम्भ कथनापेक्षया स्नेहसम्मेलनम् इति वदामः। विलम्बेन विना कार्यक्रमम् आरम्भं कुर्मः। कार्यक्रमं ध्येयमन्त्रेण प्रारम्भं कुर्मः। ध्येयमन्त्रं पठितुम् अहं सुरेश महोदयं निवेदयामि। नमस्कार भगिनी। नमस्कार सर्वेभ्यः। ध्येयमन्त्रं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। धन्यवादः भगिनी। धन्यवादः महोदय। इदानीं प्रार्थनागीतं गायति बिन्दु भगिनी। हरि ओं सर्वेभ्यः। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयम् लोकहितं मम करणीयं न भोगभवने रमणीयं न च सुखशयने शयनीयं न भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं कार्ये क्षेत्रे त्वरणीयं कार्ये क्षेत्रे त्वरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं
मनसा सततं स्मरणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं दुःखसागरे तरणीयं कष्टपर्वते चरणीयं दुःखसागरे तरणीयं कष्टपर्वते चरणीयं विपत्तिविपिने भ्रमणीयं विपत्तिविपिने भ्रमणीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे तत्र मया सञ्चरणीयं तत्र मया सञ्चरणीयं लोकहितं मम करणीयम् लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् धन्यवादाः धन्यवादः भगिनी, सम्यक् गीतवती। अधुना सर्वान् स्वागतयितुम् अतिथिपरिचयं च कर्तुं सुमन भगिनीं निवेदयामि। हरि ओम भगिनी। हरि ओम भगिनी। नमस्ते। किम् अभवत् भगिनी? सुमन भगिनी सम्यक् न श्रूयते। भगिनी, हाँ भगिनी, हाँ भगिनी, हाँ ಕೇಳಿಸ್ತಾ ಇದೆ, ಶೂಟ್ ಮಾಡಿ ಯಜಮಾನ. ಕೇಳಿಸ್ತಾ ಇದೆ? ಹಾ ಕೇಳುತ್ತೆ, ಶುರು ಮಾಡಿ, ವಿಡಿಯೋ ಆನ್ ಇಟ್ಕೊಳ್ಳಿ. ಆಯ್ತು. श्वेता, तस्याः इंटरनेट समस्या स्यात्, सम्यक् श्रूयते। तस्मै श्री गुरुवे नमः। ಈಗ ಕೇಳ ಭಗಿನಿ? ಹರಿ ಓಂ. ಹರಿ ಓಂ ಭಗಿನಿ. ಹಾಂ ಭಗಿನಿ. ಹರಿ ಓಂ. ಹರಿ ಓಂ ಕೇಳಿಸ್ತಾ ಇದೆನಾ? ಹಾಂ ಭಗಿನಿ ಶ್रूयते, ಪ್ರಾರಂಭಂ ಕರೋತು. हरि ओम नमः सर्वेभ्यः। अद्य अस्माकम् आमन्त्रणाम् अङ्गीकृत्य आगतवती अस्ति श्रीमती पूर्णिमा महेश मुल्तान् भगिनी। भगिनी चतुर्भ्यः वर्षेभ्यः संस्कृत भारती कार्यकर्त्री अस्ति। पूर्णिमा भगिन्याः उत्तरदायित्वं विकासखण्ड संयोजिता इति अस्ति। एषा सरलां सुगमां प्रवेशां परिचयं च पाठयति। संस्कृति परिचय परिष्ठानां मध्ये पूर्णिमा भगिनी प्रवचिका अस्ति। सा भगवद्गीता अपि पाठयति। एतस्याः भगिन्याः स्वागतं वचनं पुष्पैः करिष्ये। स्वागत भगिनी। अत्र आगत्येभ्यः सर्वेभ्यः शिक्षेभ्यः
छात्रेभ्यः स्वागतं वहारामि। धन्यवादः। धन्यवादः। स्नेहपूर्वक स्वागतार्थं धन्यवादः भगिनी। इदानीं धन्यवादः भगिनी। आं भगिनि। इदानीं महिलाभ्यः अतीव रोचनविषये इत्युक्ते किं? शाटिका खलु? शाटिकां आम्। क्रेतुं वयम् आपणं गच्छामः वा? इदानीम् अरुणा भगिनी, दीपा भगिनी च शाटिका क्रेतुम् आपणं गतवत्यः। ताभ्यां सम्भाषणं शृण्मः। हरि ओं भगिनी। हरि हरि ओं ओं भगिनी। भवती अरुणा भगिनी वा? आं भगिनी। वीडियो ऑन कर्तुं भवती दीपा शक्यते भगिनी वा किल? भगिनी? अरुणा आं भगिनि। अरुणा भगिनी वीडियो ऑन कर्तुं शक्यते वा? आं भगिनि। हरि ओं भगिनी। हरि ओं भगिनी। भवती अरुणा भगिनी वा? आं भगिनी। भवती दीपा किल? आं भगिनी। भवती जून् मासस्य संस्कृतकक्षायाम् अस्ति खलु? आं छात्रा अस्मि। अहं भवती तत्र दृष्टवती। आं भगिनी, अहम् अपि दृष्टवती। कथम् अस्ति भगिनी आरोग्यम्? आरोग्यं सम्यक् अस्ति भगिनी। अद्य अहं नूतना शाटिका क्रेतुम् आपणं गच्छामि इति चिन्तितवती भगिनी। भवती अपि आगच्छति वा? किमर्थं नूतनशाटिका क्रीणितुं भगिनी? आगामि मासे श्रावणमासः भविष्यति खलु। मम गृहे लक्ष्मीपूजा भविष्यति, अतः नूतना शाटिका क्रीणामि भगिनी। ओ एवं वा? अहमपि नूतनशाटिका क्रीणामि। आगामि मासे मम जन्मदिनं भविष्यति खलु। भवती जानाति वा कुत्र सम्यक् शाटिका मिलति? तत्र एव गच्छामः। आं भगिनी, जानामि। BSc गच्छामः वा? माङ्गल्यं गच्छामः वा? BSc गच्छामः भगिनी। तत्र मान्सून् रियायति अस्ति खलु। BSc बहु विशालः वस्त्रापणम् अस्ति भगिनी। तत्र विविध वस्त्राणि उपलभ्यन्ते भगिनी। सत्यं भगिनी, BSc विशाल अस्ति। भवती कीदृशी शाटिका क्रीणति इति चिन्तितवती? अहं नूतनं किम् अस्ति तदैव क्रीणामि भगिनी। पश्यतु भगिनी, BSc तत्र अस्ति। एतस्य आपणे नूतनशाटिकाः सन्ति। गच्छतु भगिनी। वाಯ್ಸ್ ब्रेक अन्तः पश्यामः भगिनी। ईदृशी कृष्णवर्णशाटिका इच्छति वा? न भगिनी, कृष्णवर्ण शाटिका मम गृहे न चलति भगिनी। पाटलवर्ण सिफान् शाटिका कथम् अस्ति भगिनी? न भगिनी, एतत् वर्णशाटिका मम समीपे अस्ति। नीलवर्ण वर्क शाटिका कथम् अस्ति? न भगिनी, नीलवर्ण शाटिका मम समीपे बहु अस्ति। मैसूर सिल्क शाटिका पश्यामः वा भगिनी? मैसूर सिल्क वा? न भगिनी, मैसूर सिल्क शाटिका मूल्यम् अधिकम् अस्ति खलु। न भगिनी, मैसूर सिल्क शाटिका एकं क्रीणामि चेत् एकं फ्री अस्ति ददाति भगिनी। ओ एवं वा? रियायती अस्ति वा? किन्तु मूल्यं न्यूनतम् अस्ति चेत् गुणवत्ता सम्यक् अस्ति वा? आं भगिनी, गतवर्षे मम सखी क्रीतवती शाटिका सुन्दरम् अस्ति, उत्तम गुणवत्ता अपि अस्ति। अस्तु भगिनी, वयं मैसूर सिल्क एवं क्रीणामः। भवती
कः वर्णम् इच्छति? अहं हरितवर्ण इच्छामि। भवती अपि कः वर्णशाटिका इच्छति भगिनी? अहं रक्तवर्णम् इच्छामि। शाटिका क्रीत्वा जलपूरिकां खादामि वा भगिनी? आं भगिनी, जलपूरिकां खादित्वा गृहं गच्छामः। अस्तु भगिनी, राम राम। राम राम भगिनी, पुनर्मिलिष्यामः। पुनर्मिलिष्यामः। सर्वेभ्यः धन्यवादः। धन्यवादः भगिन्यः, बहु बहु सुन्दर सम्भाषणं दर्शितवत्यः। धन्यवादः। अधुना नित्यसंस्कृतवर्गस्य स्वस्य अनुभवं वक्तुं सत्यनारायण महोदयम् आह्वयामि। धन्यवाद भगिनी। सर्वेभ्यः नमस्कारः। आदरणीय संस्कृत भारत्या ज्येष्ठाः भगिनी शिक्षकाः अतिथेयः मम सहपाठिनः सहपाठिन्यः च मम नमस्कारः। अद्य सर्वे अत्र किमर्थम् आगतवन्तः इति सर्वेषां जानीमः। अद्यतनपर्यन्तं नित्यसम्भाषणं शिबिरे 25 छात्राः उपस्थिताः सन्ति। वयं संस्कृतभारत्या आयोजने सम्पन्ने 30 प्रतिदिनं संस्कृत एव भाषणम् अभ्यासं कृतवन्तः। आरम्भे संस्कृते वक्तुं मम सङ्कोचम् आसीत्। अस्माकं शिक्षिकया स्नेहपूर्ण मार्गदर्शनेन शनैः शनैः मम आत्मविश्वासः वर्धितः अभवत्। अहं मन्ये यदि वयं प्रतिदिनं किञ्चित् कालं संस्कृत सम्भाषणं कुर्मः तर्हि संस्कृतभाषा पुनः जनजीवने सजीवा भविष्यति। रेखा भगिनी आरम्भस्तरे सः सा कः का अत्र तत्र कुत्र एकत्र सर्वत्र च अभिनयं कृत्वा पाठं पठितवती। तस्याः अध्यापनशैली अत्यन्त रोचका आसीत्। सा भगिनी शिष्टाचारगीतं हलो हलो मास्तु हरि ओं वदतु अत्यन्त सुन्दररीत्या प्रस्तुतवती। यदि वयं तानि नित्यजीवने प्रयुज्यते तर्हि आङ्ग्लभाषायाः स्थाने संस्कृतभाषायाः शिष्टाचारपदानां प्रयोग्यं कर्तुं शक्यते। अमृतेश्वरी भगिनी अपि अद्यतनवर्गे बहु सम्यक् पाठितवती। सा भगिनी मम उपवर्गस्य अध्यापिका आसीत्। अहं प्रतिदिनं गृहकार्यं कुर्वन् अस्ति। मम अन्य गृहकार्यनिमित्तं सर्वे गृहकार्यं न स्थापितवान्। अहं तन्निमित्तं भवत्याः क्षमां याचयामि। श्वेता भगिनी अपि अद्यतन सम्यक् अध्यापितवती। सा भगिनी सप्तककारस्य गीतं गात्वा ककारस्य परिचयं दत्तवती। शैलजा भगिनी अन्यः भगिन्यः अपि मध्ये मध्ये यदा यदा अस्माकं संशयं निरशं कृत्वा अस्मान् सम्यक् मार्गदर्शनं कृतवत्यः। संस्कृतभारत्याः विद्यालये शिक्षिकाः ज्येष्ठाः च अपि वेतन विना परोपकारमनोभावेन सेवां कुर्वन्ति स्म। तां सेवां वयं सर्वे स्मरामः। इतः परं छात्रः संस्कृतस्य सम्भाषणं व्याकरणं तत्र न परित्यजामः। इतोपि अभ्यसनम् अध्यापनं च कथं भवति द्वे सुभाषिते श्रावयामि। एकः अनभ्यासे विषं शास्त्रम् अजीर्णे भोजनं विषः मूर्खस्य विषं गोष्ठी वृद्धस्य तरुणी विषः। शास्त्र आर्जनानन्तरं
अपि तस्य मध्ये मध्ये स्मरताम् आवश्यकम्। यदि अभ्यासः न क्रियते तर्हि अर्जित विद्या विस्मृतिः भवति। अतः नित्य अभ्यासनम् आवश्यकम्। इनोपि आचार्यात् पादमादत्ते पादं शिष्यां स्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। इत्युक्ते किमपि विद्याये गुरवः प्रतिशतः विद्याम् अध्यापनम् असम्भवम्। अतः 25% आचार्यात् शिक्षिकात् अवशिष्टं 25 स्वाध्याय शेषः 25 मित्रेण सहपाठेन अहं करिष्यामि। शेषः कालक्रमेणैव लभ्यते इति। एतेषु भाषणेषु यदि किमपि दोषाः सन्ति तर्हि सः दोषाः मम एव। यदि अहं सम्यक् संस्कृते भाषितम् अस्मि तर्हि सर्वं श्रेयः मम शिक्षिकाभ्यः एव। अद्य समारोप समारंभे मह्यं किंचितं समयं दत्तं वर्गाय धन्यवादः। जय श्रीराम, जय संस्कृत। धन्यवादः महोदय। भवान् मनसि विचारम् अनुभवं च सरलतया उक्तवान्। धन्यवादः, बहु धन्यवादः महोदय। धन्यवादः। इतः परं कथा वक्तुं रेखा भगिनीं निवेदयामि। धन्यवादः। सर्वेभ्यः नमो नमः। मम नाम रेखा। अहं गृहिणी अस्मि। अहं बेळगावनगरे वसामि। अद्य अहम् एका कथां वदामि। कथायाः नाम चतुरः काकः। एकः काकः अस्ति। काकस्य पिपासा जलम् आवश्यकं, किन्तु तदा ग्रीष्मकालः। अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति, कुत्रापि जलं नास्ति। काकः जलार्थं बहु दूर गच्छति। तत्र सः एकं घटं पश्यति। काकस्य अतीव सन्तोषः भवति, किन्तु घटे स्वल्पमेव जलमस्ति। किं करोमि, जलं कथं पिबामि इति काकः चिन्तयति। काकः चतुरः। सः एकम् उपायं करोति। शीलाखण्डम् आनयति, घटे स्थापयति, पुनः गच्छति, पुनः शीलाखण्डम् आनयति, घटे स्थापयति, पुनः पुनः शिलाखण्डम् आनयति, घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः सन्तोषेण जलं पिबति, अन्यत्र सन्तोषेण गच्छति। काकः चतुरः किल। समाप्त इति कथा समाप्तं। धन्यवादः। धन्यवादः भगिनी, बहु सुन्दरकथां कथनाय धन्यवादः। अधुना स्वस्य अनुभवं वदति कविता भगिनी। नमस्कारः सर्वेभ्यः। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। मम नाम कविता राजेश। अहं राणेबेन्नूरुनगरे वसामि। अहं जून् मासस्य प्रथमदिनाङ्के संस्कृतवर्गं प्रविष्टवती। तदा वर्ग न आगवती, अतः दुःखम् अपि अभवत्। अहं कन्नड भाषा में पदवी ಮತ್ತು स्नातकोत्तर पदवी पृष्टवती, परन्तु मह्यं संस्कृत नूतन भाषा अस्ति। अस्मात् भारतीय संस्कृति संस्कार च वदतुं संस्कृतम् आवश्यकम्। एतत् संस्कृतभारती नित्यं श्रमति। वर्गे सर्वे शिक्षकाः उत्तमेन पठितवन्तः। अन्येभ्यः धन्यवादं समर्पयामि। वर्गे यदा ಅರ್ಥನ ಭವೇತ್ ಅನ್ನೋ ವಿಷಯಾತ್ ನೀತು ಭಗಿನಿ ಪಠಿತವತಿ. ನಮ್ಗೆ ಏನೇ ಡೌಟ್ ಇದ್ರೆ ನೀತು ಭಗಿನಿ ಬಾಳ ಹೆಲ್ಪ್ ಮಾಡ್ತಿದ್ರು. ಮಧ್ಯೆ ಮಧ್ಯೆ ಕ್ವಶನ್ಸ್ ಮಾಡಿ ಅವರಿಂದನೂ ಬಾಳ ಹೆಲ್ಪ್ ಆಯ್ತು ನಮಗ. ಥ್ಯಾಂಕ್ ಯು. ಅರುಣ ಭಗಿನಿ वर्गे अत्यंत लघु फाल अस्मि।
संस्कृतभाषा मध्यं नूतनप्रपञ्चं ಅಕಾರಯ ಪರಿಚಯಿಸಿ ನಂಗೆ ನೂತನ ಪ್ರಪಂಚಕ್ಕೆ ಬಂದಂಗಾಯ್ತು ಸಂಸ್ಕೃತ ವರ್ಗಕ್ಕೆ ಬಂದ ಮೇಲೆ. सर्वेभ्यः धन्यवाद. धन्यवादः भगिनी. भवत्याः अनुभवं सर्वेषां संस्कृत पठितुं नूतन उत्साहं ददाति इति मन्ये. धन्यवादः भगिनी. संस्कृतपाठनात् पूर्वं शिष्टाचारः शिक्षणायः. अधुना श्रीलक्ष्मी भगिनी शिष्टाचारगीतं गायति. नमस्कार सर्वेभ्यः. हलो हलो मास्तु हरि ओं वदतु. हलो हलो मास्तु हरि ओं वदतु. हरि ओं. गुड मॉर्निंग मास्तु सुप्रभातं वदतु. गुड मॉर्निंग मास्तु सुप्रभातं वदतु. सुप्रभातम्. प्लीज मास्तु कृपया वदतु. प्लीज मास्तु कृपया वदतु. कृपया. सॉरी मास्तु क्षम्यतां वदतु. सॉरी मास्तु क्षम्यतां वदतु. क्षम्यता. ऑल द बेस्ट मास्तु शुभं भूयात् वदतु. ऑल द बेस्ट मास्तु शुभं भूयात् वदतु. शुभं भूयात्. थैंक यू मास्तु धन्यवादः वदतु. थैंक यू मास्तु धन्यवादः वदतु. धन्यवादः. कंग्रेट्स मास्तु अभिनंदनं वदतु. कंग्रेट्स मास्तु अभिनंदनं वदतु. अभिनंदनं. वेरी गुड मास्तु उत्तमं वदतु. वेरी गुड मास्तु उत्तमं वदतु. उत्तमं. See you later मास्तु पुनर्मिलामः वदतु. See you later मास्तु पुनर्मिलामः वदतु. पुनर्मिलामः. गुड नाइट मास्तु शुभरात्रिः वदतु. गुड नाइट मास्तु शुभरात्रिः वदतु. शुभरात्रिः. टाटा बाय मास्तु राम वदतु. टाटा बाय मास्तु राम वदतु. राम. भगिनी वीडियो उद्घाटयतु कृपया. भवत्याः पुत्री वा पुत्र वा? यः पुत्री. उत्तमं, बहु उत्तमं. धन्यवादः भगिनी. धन्यवादः भगिनी. बहु उत्तमं भगिनी. बहु सम्यक् गीतवती. धन्यवादः. इदानीम् एकं सुभाषितं वक्तुं विजय महोदयं निवेदयामि. धन्यवाद भगिनी. उद्यमेनैव हि सिद्धन्ति कार्याणि न मनोरथै. नास्ति सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगः. धन्यवादः. हृत्पूर्वक धन्यवादः महोदय. इदानीं स्वस्य अनुभवं वक्तुं सुनीता भगिनीं प्रार्थये. सर्वेभ्यः नमस्कारः. शृणोति वा? आं भगिनी. सर्वेभ्यः नमस्कारः. अहं सुनीता लद्वा अस्मि. अहं 55 वर्षीया अस्ति. हरिहरनगरे वसामि. मम भगिनी सुमन एतस्य कक्षायां संस्कृतविषयं पठति. सा मम कृते संस्कृत कक्षा विषयं सूचितवती. गृहे स्थित्वा अहम् अस्यां कक्षायां पठितुं सरलम् इति मन्ये अहं तां कक्षां प्रविष्टवती. गृहपित्वात् एत मम कृते श्रेष्ठम् अस्ति. गृहे अस्ति. आरम्भे कक्षा कठिना अभवत्, किन्तु दिने दिने पठेन् रुचिः प्राप्तवती. शिक्षकाः सूचनाः सन्ति. ते सरलतया स्नेहपूर्वकं च पाठयति. ते गृहकार्यमपि ददाति. बहवः दोषाः
कृताः। अमृतेश्वरी भगिनी मां दूरवाण्या आह्वाय स्नेहपूर्वकं मम दोषान् सम्यक् कृतवती। एतेन अहम् अतीव सन्तुष्टा जाता। स्वल्पं परिश्रम कृत्वा अहमपि पठितुं शक्नोमि इति मम विश्वासः अभवत्। मम विश्वासः दृढः जातः यत् अहं संस्कृतशिक्षिका अपि भवितुं शक्नोमि। संस्कृतभाषां शिक्षतमाना अहं गौरवम् अनुभवति। गृहिणी भूत्वा अपि तत् कर्तुं शक्यम्। उत्तमान् गुरून् लब्ध्वा अहम् अतीव सन्तुष्टा अस्ति। सर्वे शिक्षकः भगिन्याः महोदयाः वदन्ति। धन्यवादः सर्वेभ्यः। धन्यवादः भगिनी। भवत्याः मनसि विचारम् अनुभवं च सरलतया उक्तवती भवती। धन्यवादः। धन्यवादः। आं भगिनि। अधुना अस्माकं शिक्षिका वत्सला भगिनीम् अस्माकं प्रति किञ्चित् वाक्यानि वक्तुं निवेदयामि। नमः सर्वेभ्यः। अहमेव कक्षां प्रति सम्यक् आगन्तुं न शक्तवती इति कारणेन अहं क्षमा याचे। कार्यक्रमः आसीत्, बेङ्गळूरु गतवती, अनन्तरम् अतिथयः आगतवन्तः गृहं प्रति। अतः प्रथमं छात्राणां कृते अहम् अभिनन्दनानि वदामि। एकमासात् अधिकानि दिनानि भवन्तः पठितवन्तः, बहु सहिष्णुतया पठितवन्तः। अतः सर्वेभ्यः अभिनन्दनानि। अनन्तरं कक्षा कथम् आसीत् इति प्रश्नः। सर्वाः शिक्षिकाः बहु सम्यक् पाठितवत्यः। किमर्थं पाठितवत्यः? सर्वे शिक्षिकाः सिद्धतां कृत्वा एव आगमिष्यन्ति, परन्तु एषाः शिक्षिकाः बहु उत्साहेन पाठितवत्यः। उत्साहः कुतः आगतः इति प्रश्नः कुर्मः चेत् छात्राः उत्सुकाः आसन् इति कारणेन तेषां प्रतिस्पन्दनं बहु सम्यक् आसीत्। छात्राणां प्रतिस्पन्दनम् अस्ति किल, छात्राः एवमेव उपविष्टवन्तः चेत् शिक्षिकाणाम् उत्साहस्य नाशः भवति। अतः छात्राः अग्रे आगच्छेयुः। आक्षन् एण्ड् रियाक्षन् समानं भवेत्, तदा एव कक्षा सम्यक् प्रचलन्ति। अनन्तरं दोषाः सर्वेषाम् अपि भवति। वयं सर्वे छात्राः एव, अतः अस्माकमपि दोषाः भवन्ति। यथा वयं वदामः, संस्कृतदोषः भवति चेत् अपि वदामः चेत् एव अभ्यासः भवति। इदानीम् अस्माकं शिक्षिकाणां मम अपि भाषावर्धनम् अभवत् इति एव चिन्तनीयम्। दोषाः भवन्ति, परन्तु यदा वारं वारं वदामः तदा अस्माकम् अपि अभ्यासः भवति, तेन भाषावर्धनम् अस्माकम् अपि भवति। अतः एषा कक्षा बहु सम्यक् आसीत्। सर्वे छात्राः बहु उत्सुकाः आसन्, तथापि पुरुषाः अत्र बहु उत्सुकाः। सामान्यतया किं भवति, पुरुषाः लास्ट् बेञ्च् स्टूडेण्ट्स् भवन्ति। आह्वयामः चेत् अपि अन्म्यूट् एव न कुर्वन्ति, सर्वे म्यूट् कृत्वा उपविशन्ति। सामान्यतया सर्वे न सन्ति तथा सामान्यतया। अतः अत्र सर्वे सत्यनारायण महोदय, अनन्तरं अन्य एकः महोदय, ध्येयमन्त्रं सुरेश महोदय, सर्वे बहु उत्सुकाः आसन्। अतः मम तु अहम् एव मिस् कृतवती, 10 दिनानि मिस् कृतवती इति मम खेदः अपि अस्ति। बहु सम्यक् अभवत् कक्षा, शिक्षिकाः बहु सम्यक् आसन्, बहु उत्साहेन पाठितवत्यः। मम तु बहु सन्तोषः जातः। धन्यवादः सर्वेभ्यः। हरि ओं भगिनी। आं भगिनि। धन्यवादः वत्सला भगिनी, भवत्याः मार्गदर्शने वयं कृतज्ञ स्मः।
सर्वान् छात्राणां शिक्षकाणां प्रशंसा कृत्वा अस्माकम् उत्सवं वर्धितुं धन्यवादः भगिनी। हरि ओम्। श्रूयते वा भगिनी? हा, श्रूयते भगिनी, वदतु। श्रूयते। आम् आं भगिनी, धन्यवादः। अधुना अस्माकम् अन्य एका ज्येष्ठा शिक्षिका शैलजा भगिनी अस्माकम् उद्देश्य वदतु इति प्रार्थये। एवं वा? हा, शैलजा भगिनी, ಒಂದೇ ನಿಮಿಷ. पूर्णिमा भगिनी वदतु, अनन्तरं भवत्याः अन्ते भवति। इदानीं पूर्णिमा भगिनीं निवेदयामि, कृपया अतिथिभाषणं करोतु इति निवेदयामि। हरि ओम्। सर्वेभ्यः शुभमध्याह्नः। अतिथि इति न वदन्तु सर्वाः, यतः अत्र स्थिताः ज्येष्ठाः भगिन्यः। हरि ओम्। श्रूयते वा मम ध्वनिः? आं भगिनि। आं भगिनि। अस्तु। अत्र उपस्थिताभ्यः सर्वाभ्यः शिक्षिकाभ्यः अहं नमस्करोमि। यतः अत्र ये ज्येष्ठाः सन्ति, अत्र अहम् अतिथि इति अत्र अहं न शक्यते। यतः ज्येष्ठाः अत्र शैलजा भगिनी वा, वत्सला भगिनी, कृष्णवेणी भगिनी सर्वे अत्र सन्ति। अहं किं चिन्तयन्ती आसं पूर्वे, नित्यसंस्कृतम् अर्थात् आरम्भे अहमपि तत्र एव उपविश्य पाठं पठितवती, पुनः पाठितवती। इदानीम् ईदृशी मां कृष्णवेणी भगिनी उपाविशति अधुना। यतः एतद् अस्ति, एतद् मम इति, एतद् ननगे एतद् बेले इति न, एतद् संस्कृतस्य एव इति अहं वदामि। यतः एतावत् पर्यन्तं भवन्तः सर्वे नित्यसंस्कृतम् एकमासपर्यन्तं यद् ये पठितवन्तः बहु सम्यक् पठितवन्तः इति। आरम्भतः एतावत् पर्यन्तं भवन्तः संस्कृतेन एव सर्वं उक्तवन्तः, अर्थात् सम्भाषणं वा भवतु, अनन्तरं गीतं वा भवतु, अनिसिके अभिप्राय, एते सर्वं संस्कृतेन एव, तदपि निरर्गलतया उक्तवन्तः। तादृशं भवन्तः पठितवन्तः, अर्थात् शिक्षिकाभ्यः प्रथमम् अहं नमस्करोमि, तादृशं पाठितवन्तः इति। एतदेव यदि वयं पश्यामश्चेदेव ज्ञायते बहु सम्यक् पाठितवन्तः शिक्षिकाः इति। तादृशं भवन्तः अपि सिद्धाः। इदानीं यदि भवन्तः किमपि कानिचन वचनानि वयं शृण्मः चेत्, एतद् आरम्भस्य, एतत् संस्कृतस्य अध्ययनस्य आरम्भः इति न वदन्ति एव, तादृशम् अस्ति भवन्तः सम्भाषणकौशल्य। बहु प्रौढता इदानीमेव आरम्भिकस्तरे एव अस्ति, अर्थात् अग्रे यदि भवन्तः गच्छन्ति तदा तद् किं भवति, तद् वयमेव अत्र एव भूत्वा तद् द्रष्टव्यं भविष्यति। यतः संस्कृतभारती किं तादृशमेव कार्यं कुर्वत् अस्ति, अर्थात् एतद् संस्कृतभाषायाः पुनरुज्जीवन इति वदामः खलु, तादृशं सामान्यजनेभ्यः संस्कृतस्य व्यावहारिकभाषा भवेत् इति चिन्तनं स्थित्वा सर्वत्र, अर्थात् तद् जगत्तिनाद्यन्त इति वयं वदामः खलु, तद् सर्वत्र इदानीं संस्कृतस्य प्रचारः कुर्वन्तः सन्ति संस्कृतभारत्याः सर्वाः सदस्याः। तादृशम्, अर्थात् ईदृशी वयं संस्कृत सम्भाषणशिबिरं वा भवतु, नित्यसंस्कृतं वा भवतु, एतद् अस्माकम् उत्तरकर्णाटकस्य नित्यसंस्कृतम् एतद् कार्यालयस्य एतद् नूतनम् आयोगः एतद् गतवर्षात् आरम्भः अभवत्। बहु सम्यक् अत्र ये पठितवन्तः नित्यसंस्कृतम् अस्मिन् स्तरे एकमासपर्यन्तं प्रतिदिनं बहु सम्यक् भवन् अस्ति। इदानीम् अहं श्रुतवती भवन्तः सर्वे तादृशं भवतः तत्र वचने आसीत्, बहु अत्र वयं वदामः प्रौढता इदानीमेव अस्ति। यदि पुनः भवन्तः अग्रे गच्छन्ति चेत् इतोपि वर्धनं भविष्यति एव।
अतः अत्र किमस्ति पठितुम् अग्रे एतदेव प्रथमसोपानम् इति वदामः। अग्रे अस्माकं पत्राचारद्वारा अर्थात् प्रवेश परिचय शिक्षा कोविदपर्यन्तम् अस्ति अत्र। अनन्तरं सप्ताहमेलनं मातृमेलनं बहु अस्ति संस्कृतभारती द्वारा बहु कार्यक्रमाः प्रचलन्ति। एतस्य किं भवति, वयं यदि संस्कृतं सम्यक् पठामः चेत् अस्माकं गृहे ये बालाः भवन्ति तेभ्यः वयं पाठितुं शक्नुमः खलु। तादृशम् अर्थात् एतस्य मनेಯಲ್ಲಿ वयं संस्कृत इति वयं पठामः चेत् एतस्य अर्थः केवल एतत् संस्कृत भाषा इति न, एतत् केवल एका भाषा इति न वयं वदामः। एतद् अस्माकं मनसि किम् अस्ति तत् संस्कारं तद् किं बहिः एतद् किम् आनयितुम् एतत् संस्कृतभाषा किं करोति, साहाय्यं करोति। अर्थात् संस्कृतभाषायां किम् अस्ति एतस्य अस्मिन् अर्थात् संस्कृतभाषायाम् एकमेकं पदं वा भवतु तस्य कारणम् अस्ति। अर्थात् इदानीं वयं किमपि कर्षति इति कृष्णः इति वयं वदामश्चेत् तत्र एकं महत्तरं किम् अस्ति तत्र अर्थः वर्तते। अर्थात् ಎಲ್ಲರನ್ನೂ ತನ್ನತ್ತ ಪ್ರೀತಿಯಿಂದ ಆಕರ್ಷಿಸುವನು ಇತಿ ವಯಂ ವದಾಮಃ। ಅನಂತರಂ ರಮತೆ ಇತಿ ರಾಮಃ, ಯಾರನ್ನ ನಾವು ನೆನೆಯೋದ್ರಿಂದ ನಮ್ಮ ಮನಸ್ಸು ಆನಂದಗೊಳ್ತದೆಯೋ ಅದಕ್ಕೆ ನಾವು ರಮತೆ ಇತಿ ರಾಮ। ಏಕಂ ಕಾರಣಂ ಅತ್ರ ಪ್ರತಿಯೊಂದು ಪದೇ ಅರ್ಥಾತ್ ಪ್ರತಿ ಪದೇ ಏಕಃ ಅರ್ಥಃ ಅತ್ರ अस्ति संस्कृतभाषायां। पुनः इदानीं गुरु इति वदामः। गु अर्थात् अज्ञान, रु इति अर्थ तद् अज्ञाननिवारणाय किं वदति तद् रु इति वदामः। तादृशं गुरु अर्थात् ಅಜ್ಞಾನದ ಕತ್ತಲೆಯಿಂದ ತದ್ ಅಜ್ಞಾನದ ಕತ್ತಲೆಯನ್ನ ಹೋಗಲಾಡಿಸುವವನು ಯಾರು ಇತಿ ವದಾಮಶ್ಚೇತ್ ತದ್ ಗುರು ಇತಿ ವದಾಮಃ। सर्वेषां भाषायां जननी इति वदामः संस्कृतभाषां वयम्। अतः किम् एतद् यदा स्वामी विवेकानन्दः उक्तवान् खलु तदेव संस्कृतस्य शब्दानाम् उच्चारणसमये एतद् अस्माकं किम् अस्माकं विशिष्टशक्तिम् एतद् किम् उद्घाटयितुम् एतस्य एव साहाय्यं भवति इति। अर्थात् अस्माकम् आत्मविश्वासः यत्र भवति यदा अस्मासु संस्कृतस्य प्रयोगः संस्कृतभाषायाः किमपि वयं वदामश्चेत् तत्र किं भवति तद् विशिष्टरूपेण भवति। अंबेडकर डॉक्टर बी.आर. अंबेडकर महोदय अपि उक्तवान् संस्कृत केवल एतस्य एकस्य एव न इडि भारते एव तद् किं भवति अस्माकं एतद् बन्धं रचयति। तादृशं सामर्थ्यः कुत्र अस्ति अस्माकं संस्कृतभाषायाम् अस्ति इति सः अपि तदा उक्तवान् अस्ति। केचन जनाः वदन्ति एतद् एकस्य समुदायस्य भाषा तादृशं वदति तद् न एव, एतद् सर्वेषां भाषा अस्ति। अतः वयं सर्वे अत्र किं संस्कृतस्य वयं एतावत् पर्यन्तं न जानीमः, इदानीम् आरम्भं कृतवन्तः खलु। अतः एतस्य इदानीं संस्कृतस्य वयं संस्कृतं यदा रक्षामः तदा संस्कृतं किं करोति अस्मासु भवति यद् संस्कृतम् अर्थात् संस्कारं तद् रक्षति इति। केवल संस्कृतम् इति एका भाषा इति वयं पठितुं न शक्नुमः। यत् अत्र किमपि वयं सम्भाषणं यदा कुर्मः तदा सरियाद उच्चारणे इति वयं वदामः खलु। यदा वयं संस्कृतं न जानीमः इति चिन्तयामः तदा किमपि उच्चारणदोषाः भवन्ति एव, परन्तु यदा वयं संस्कृतं पठामः तस्मिन् समये किं किं भवति अस्माकं बहु स्नायुवर्धनमपि भवति, अनन्तरम् उच्चारणस्पष्टता भवति। किमपि श्वासोच्छ्वासस्य तद् श्वास उच्छ्वास वयं कुर्मः तस्यापि तद् वर्धनं भवति। अत्र अनन्तरं किं भवति स्मरणशक्तिः अपि वर्धते, पुनः एकाग्रते अपि भवति। अत्र तत् सर्वं
एतस्य अर्थात् एतस्यां भाषायाम् अस्ति एव, परन्तु वयम् इदानीं सर्वम् एकम् एकम् अत्र वयम् आगतवन्तः, अतः पुनः यदा वयम् एतस्य एव प्रतिदिनं अर्थात् पठनं कुर्मः, सम्भाषणं कुर्मः, तदा इतोपि वर्धनं भवति। यदा अत्र अन्यदेकं संस्कृतस्य व्याकरणस्य सौन्दर्यः कीदृशः अस्ति इति वयं वदामः चेत् अत्र एकं वाक्यं भवति, रामः वनं गच्छति इति वदामः खलु। अत्र किं, रामनु काडिगे होगुत्ताने इति एकं वाक्यमस्ति। अत्र एतस्य वाक्यं वयम् इतस्ततः कृत्वा अपि वदामश्चेत् एकमेव अर्थः भवति। कथम्? इदानीं रामः वनं गच्छति, वनं रामः गच्छति, एतस्य अर्थः अपि एतदेव, गच्छति रामः वनम्, एतत् सर्वस्य वाक्यानाम् अर्थः एकः एव भवति। तादृशं विशिष्टता अस्यां भाषायां वर्तते। अतः वयम् एकं लघुकथां वयं शृणुमः चेत्, एकः वयं पूर्वे गुरुकुल इति वयं जानीमः। अहं तु सरलतया एतद् बहु स्पीड् अभवत् वा, क्षम्यताम्। इदानीम् एकां कथां वयं शृणुमः चेत्, पूर्वे गुरुकुल पद्धतिः आसीत्, सर्वे तत्र एव गत्वा अभ्यासं कुर्वन्ति स्म, तत्र गुरुः यद् वदति तदेव पठन्ति स्म। तस्मिन् एव समये एकः वरदराज इति एकः बालकः आसीत्, सः अपि तत्र पठन् आसीत्। तदा सः बहु मुग्धः आसीत् वरदराजः, परन्तु तस्य किम् आसीत्, किमपि वा पाठयतु, किमपि वा बोधयतु, तस्य मनसि एव न तिष्ठेत्, तादृशं भवन् आसीत्। सः गुरुवर्यः किमपि वा बोधयति, सः तस्मिन् एव समये किञ्चित् स्मरणे भवति, अनन्तरं विस्मृतवान्, तादृशमेव प्रतिदिनम् ईदृशम् एव अभवत्। एकदा किम् अभवत्, गुरुवर्यः उक्तवान्, प्रतिवारं यदा यदा अहं पाठयामि स्मरणे एव न भवति, किं करणीयं? मास्तु वरदराज, इदानीं भवतः ललाटे किमपि एतस्य विद्यायाः रेखा एव नास्ति प्रायशः, अतः भवान् किं करोति, इदानीं गृहं गच्छतु, तत्र भवन्तः मातापितरौ कृषिकार्ये भवान् किं करोतु, साहाय्यं करोतु इति सः गुरुवर्य तं प्रेषितवान्। सः बहु दुःखेन गृहं, निराशया सः गृहं गतवान्, परन्तु मध्याह्नस्य समये आसीत्, तत्र एव एकः कूपः तत् दृष्टवान्, तस्य किञ्चित् जलं पीत्वा अहं गच्छामि इति तत्र गतवान्। तत्र महिलाः सर्वे आगत्य तद् किं नीरु सेत्ता इद्रु, जलम् आनयित्वा ते गृहं गच्छन्ति स्म। तदा एषः वरदराज किं कृतवान्, तत्र एव किञ्चित् जलं पीतवान्, अनन्तरं तत्र एकं दृष्टवान् सः, किं तत्र वयं यदा नीर् सेदि वयं तादृशं रज्जुः भवति खलु, हग्ग, तद् किम् अभवत्, तद् स्वीकरणसमये तद् कट्टे इति वदामः खलु, तत्र गेरे एकं तत्र मार्क् आसीत्, तद् दृष्टवान् सः वरदराजः, किम् एतदिति। अनन्तरं तट्टने अर्थात् एकम् आलोचना आगतं तस्मै, एतद् मार्क् अस्ति अत्र, तत्तु बहु मृदु अस्ति रज्जुः, एतद् अत्र एतत् शिलाखण्डस्य एतत्तु बहु गट्टि एव अस्ति तादृशं, परन्तु अत्र एतद् रेखा अस्ति चेत् अहं प्रतिदिनम् इतोपि श्रद्धया पठामि चेत् किमपि अहं पठामि, किमपि अहं साधनं करोमि इति चिन्तनं तदा आगतं तस्मै। तदा अहं यदा सः गच्छन् आसीत् गृहं, तत्र न गतवान् एव, सः पुनः गुरुकुलं गतवान्। पुनः किम् अभवत्, तत्र
गुरुवर्य आसीत् तत्र साक्षात् गत्वा पुनः एकवारं मह्यम् अवकाशं ददातु गुरुवर्य, कृपया अहं सम्यक् पठामि इति श्रद्धया सः विनम्रतया सः महोदयं प्रार्थनां कृतवान्। तदा तस्य मनसि, तस्य मुखे, तस्य वदने तद् तादृशं भावः आसीत्। तद् दृष्ट्वा गुरुवर्य अस्तु भवतु इति सः किम् अभवत्, अवकाशः दत्तवान्। तदारभ्य सः रात्रि अहोरात्रि अर्थात् रात्रि हगलु दिनालु प्रतिदिन सः अभ्यासं कृतवान्। तदा अग्रे इदानीं सर्वे पठन्तः सन्ति किं संस्कृतस्य व्याकरण लोकस्य अत्यन्त श्रेष्ठ विद्वांसः श्री वरदराजाचार्यः इति। सः एव लघुसिद्धान्तकौमुदी इति एकः महान् ग्रन्थं सः एव लिखितवान्। अर्थात् इदानीं तद् सः किं कृतवान्, तद् रज्जुं दृष्ट्वा, तद् कट्टे, तद् मार्क् दृष्ट्वा तस्य मनः चेञ्ज् अभवत्। इदानीं वयमपि इदानीम् एकमासपर्यन्तं वयं पठितवन्तः, अग्रे क्लिष्टं भवति वा कष्टं भवति वा इति तादृशं मनसि न भवितव्यं। तद् प्रतिदिनं ते महिलाः तादृशं जलम् आनीय ते गच्छन्ति, तदा मार्क् भूत्वा तादृशम् आसीत्। यदि वयमपि आहग्तर किञ्चित् इदानीम् इतः पर्यन्तं श्रुतम् एवं वा? खलु सर्वेभ्यः श्रूयते वा? आं भगिनि, आं श्रूयते वा? तदेव तादृशं ಯಾವ ರೀತಿ ಆ ಹಗ್ಗ ಎಳೆದು ತದ್ ಮಾರ್ಕ್ ಅಭವತ್, तद् मृदु एव हग्ग, परन्तु एतावत् पर्यन्तं वयं सर्वे मिलित्वा, भवन्तः सर्वे मिलित्वा पठितवन्तः। एतावत् पर्यन्तम् एतदेव बहु अधिकम् अभवत्। इदानीं भवन्तः सर्वे निरर्गलतया सम्भाषणं कर्तुमपि शक्यते। कदा शक्यते? यदा प्रतिदिनं सम्भाषणम् एकहोरापर्यन्तं भवन्तः सर्वे एकहोरापर्यन्तं संस्कृतस्य सम्भाषणं वा किमपि वा, परन्तु संस्कृतार्थाय एकहोरा भवन्तः ददति चेत्, इतो वरदराजनः आचार्यः तादृशं लघुसिद्धान्तकौमुदीम् एव रचितवान्। इदानीं वयं सर्वे अत्र स्मः, वयमपि आरम्भे किमपि न जानीमः एव। अहं तु सम्भाषणं कथं मम सम्भाषणं कीदृशम् आसीत्, अर्थात् अहं होगुत्तेने, सः बन्दळु, तादृशं सः बन्दनु, तादृशमेव आसीत्। भवन्तः अपि इदानीमेव यद्यत् भवन्तः जानन्ति तत् संस्कृतेन एव सम्भाषणं, यद्यद् भवन्तः न जानन्ति तस्मिन् स्थाने अस्माकं प्रादेशिकभाषा वा अस्माकं गृहे यद्यद् वयं सम्भाषणं कुर्मः तद् तत्र योजयित्वा तद् किं करणीयं, सम्भाषणं करणीयं। तदा किं भवति, तदा अस्माकं संस्कृतभाषा वर्धते। अस्माकं पुनः किं भवति, एतदेव अस्माकम् इदानीं सर्वत्र भवन्तः पश्यन्ति, सर्वे अन्येषु देशेषु संस्कृतस्य कंपल्सरी इति एकं विषयं तत्र कृतवन्तः एव। अत्र अस्माकं तु देवभाषा एतत् संस्कृतं, भारतस्य भाषा अपि एतत् संस्कृतम् एव अस्ति। वयं यदि न पठामः चेत् किं कथम् अर्थः, वयं सर्वे यदा संस्कृतं पठामः, अस्माकं गृहे अपि पुत्राणां कृते वयं पाठयामश्चेत् इतोपि अस्माकं संस्कृतिः अपि अत्र अस्मासु एव भवति इति अहं वदामि। केवल एतत् संस्कृतस्य परीक्षार्थं वयं पठनीयं न, अस्माकम् अर्थात् इदानीम् अस्माकं स्मरणशक्तिः अपि वर्धते, अस्माकम् उच्चारणस्पष्टता अपि भवति, तादृशं सर्वं भवति। अतः सर्वे भवन्तः एतावत् पर्यन्तं बहु सम्यक् सम्भाषणं जातं, भवन्तः दृष्ट्वा बहु सन्तुष्टा अभवम् अहम्। एतद् अवकाशः दत्तवन्तः भगिन्यः सर्वेभ्यः धन्यवादं व्याहृत्वा अहं विरमामि। धन्यवादाः सर्वेभ्यः।
धन्यवादः भगिनी। अस्माकं सम्भाषणं श्रुत्वा भवतीं सन्तोषम् अभवत् इति उक्त्वा अग्रे पठितुम् उत्साहं दत्तवती भवती। संस्कृतभाषा केवलम् एका भाषा नास्ति, अपि तु अस्माकं भावनां प्रदर्शयितुम् एकं सरलसाधनम् अस्ति। प्रत्येकपदस्य एककारणम् अस्ति। उदाहरणशब्द स्वीकृत्य उक्तवती भवती। हृत्पूर्वक धन्यवादः भगिनी। इतः परं वयं सर्वे संस्कृतभाषायाः वर्धनं कुर्मः इति अहं वदामि भगिनी। धन्यवादः भगिनी। अधुना अस्माकम् अन्यज्येष्ठा शिक्षिका शैलजा भगिनीम् अस्माकम् उद्देश्य वदतु इति प्रार्थये। अन्त्यमस्तु वा इदानीमेव? अन्येक अस्ति भगिनी। अस्माकं मध्ये अस्ति एका ज्येष्ठा हर्षदा जठर् भगिनी। तस्यै स्वागतं व्याहरामि इति अहं वदामि भगिनी। स्वागतं भगिनी। नमस्ते भगिनी। नमस्ते। अस्तु। आं भगिनी, शैलजा भगिनी वदतु। नमस्ते सर्वेभ्यः, शुभापराह्नः। अत्र एकमासपर्यन्तं सम्यक् रीत्या प्रचलत् आसीत् नित्य संस्कृत सम्भाषणवर्गः इति। बहु आनन्दस्य विषयः। अत्र एतस्मिन् वर्गे 10 शिक्षकान् विहाय न्यूनातिन्यूनं 40 जनाः पञ्जीकरणं कृतवन्तः। तथापि 80% जनाः अत्र आगच्छन्तः सन्ति। अत्रापि डिस्टिंक्षन् अभवत्। 80% जनाः आगतवन्तः सम्यक् रीत्या। तथा प्रतिदिनं 25 जनाः आगतवन्तः स्म। तदर्थं अत्रापि डिस्टिंक्षन्। अनन्तरम् आगतवन्तः चेदपि 80% आगतवन्तः चेदपि अत्र 100% फलितांशं स्वीकृतवन्तः वयम् इति बहु आनन्दस्य विषयः। अत्रापि 10% तत्र डिस्टिंक्षन् द्वयमपि बहु आनन्दस्य विषयः। अनन्तरं सर्वे अपि बहु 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 उत्साहेन अधीतवन्तः। अत्र एकमासपर्यन्तं 8 दिनानि अपि स्वीकृतवन्तः वयं। तदा अधीतवन्तः इति अस्मभ्यं तु बहु आनन्दस्य विषयः। अनन्तरं मध्ये बहु प्रश्नान् पृच्छन्ति स्म। ते सर्वे प्रश्नं प्रष्टुमपि ज्ञानस्य आवश्यकता अस्ति। यत्र कुत्रापि एवमेव प्रश्नं पृच्छामि इति न। अत्र न अवगतम् इत्युक्ते तत्र ज्ञानं भवतु। न अवगतं चेदपि किं प्रश्नं पृच्छामि अहम् इति ज्ञानस्य आवश्यकता बहु अस्ति। तद् प्रतिदिनं तद् परस्पर प्रश्नोत्तर मालिका अभवत्, बहु सम्यक् अभवत्। अनन्तरम् अस्मिन् दिने वर्गस्य समारोपः नास्ति, वर्गस्य समारम्भः इति चिन्तयामः वयं सर्वे। अत्र प्रथम किम् उक्तवान्? अस्तु, वर्गस्य आरम्भं कुर्मः इति उक्त्वा सर्वेषां कृते अहम् आशीर्वादं वा अथवा किं वा सम्यक् पठन्तु, अग्रे अपि आगच्छन्तु। किम् अभवत् इत्युक्ते सर्वे उक्तवन्तः किं श्वः एव समाप्स्यते वा, अग्रे न नयति वा, प्रतिदिनं कुर्वन्तु भगिन्यः इति तावत् उत्साहः तेषां मुखे। बहु संस्कृतं सम्यक् आगच्छन्ति स्म। अनन्तरं मध्ये अहं भगिनीं वा महोदयं वा स्वीकृत्य एकं वाक्यं करोमि स्म। तदा यारिगाद्ರೂ किञ्चित् खेदः भवति चेत् कृपया क्षम्यताम्, अस्तु वा? इदानीं इतः पर्यन्तं किञ्चित् वचनपुष्पैः अहम् उक्तवती। तत्र विरमामि। जयतु भारतं, जयतु मनुकुलं, जयतु नित्यसंस्कृतम् इति उक्त्वा अहं विरमामि। धन्यवादः। राम राम।
धन्यवादः भगिनी, भवत्याः वचने एकं नूतन ऊर्जां ज्वलयति इति मन्ये भगिनी। भवती अस्माकं सम्भाषणदोषः निवारयित्वा भाषावर्धनाय बहु सहायं कृतवती भगिनी। हृत्पूर्वक धन्यवादः। अस्माकं पक्षात् सर्व छात्राः पक्षात् धन्यवादं अर्पणं करोमि भगिनी। इदानीं गत एकमासतः सर्वाः शिक्षिकाः एकाग्रतेन पाठितवत्यः। छात्राः अपि निष्ठेन पठितवन्तः। सर्वान् अभिनन्दनानि धन्यवादाः च दातुं सुब्रह्मण्यमहोदयं निवेदयामि। सुब्रह्मण्य महोदय, नास्ति वा इति भगिनि। अस्तु, अग्रिम स्वीकरोतु। अग्रिम शान्तिमन्त्र अस्ति भगिनि। यस्य कस्यापि आसीत् किल अनुभवकथनम् इतोपि? नीतु भगिन्याः अस्ति किल? सत्यम्। नीतु भगिनी अपि नास्ति वा? नीतु भगिनी अस्ति। आं भगिनि। आं भगिनि, ताम् आह्वयतु इति उक्तवती। आम्। अधुना नित्यसंस्कृतवर्गस्य स्वस्य अनुभवं वक्तुं नीतु भगिनीं निवेदयामि। नीतु भगिनी, भवती अपि शृणोति वा? आम् आं भगिनि, वदतु भगिनि। एकक्षणम्। सर्वेभ्यः प्रणाम। मम नाम नीतु संघवी। अहं हुब्ली नगरे वसामि वा। भगिनी ऑन करोतु। श्वेता गुरुमा, इसमें ऐसा है, वो जो आपने थोड़ा करेक्शन करके भेजा था ना, वो वाला पेज मोबाइल में है। अगर वो ऑन करती हूँ ना तो वीडियो ऑन नहीं होता है मेरा। अस्तु भगिनी, चलतु। क्षम्यतु। एकवारम् उद्घाटयतु, अस्तु वा? हाँ, ये बोलने के बाद मैं ठीक है। हाँ, अस्तु। अहं हृदयेन सर्वेषां प्रणामं करोमि। एकः मासात् पूर्वं गायत्री गुरुमायाः प्रेरणया अहम् एतत् कक्षाम् आगतवती। एतत् कक्षाद्वारा संस्कृतं भाषायां निपुण अभवम्। संस्कृतकक्षाद्वारा अहं संस्कृतस्य महत्त्वं, सम्यक् उच्चारणं, नूतनं शब्दं च ज्ञातवती। इदानीम् अहं सरलरीत्या संस्कृते वार्तालापं कर्तुं शक्तवती। अहं सर्वे मम सवर्ती मम सर्वे सर्वतः बहु अनुमोदना करोमि। तथा मम गुरुवर्याः शैलजा भगिनी, वत्सला भगिनी, श्वेता भगिनी, अमृतेश्वरी भगिनी, रेखा भगिनी, बहु धन्यवादं समर्पयामि। अग्रे अपि अहं संस्कृतकक्षायाः सम्पर्के भवितुम् इच्छामि। धन्यवादः। धन्यवादः भगिनी, भवत्याः अनुभवं सर्वेषां संस्कृत पठितुम् उत्साहं ददाति इति अहं चिन्तयामि। धन्यवादः भगिनी। ऑन करोतु, वदनं दर्शयतु। अस्तु।
अग्रे इतः परम् एकमासतः नित्यसंस्कृत वर्गं प्रचलितः स्मः। सर्वे शिक्षिकाः बहु सम्यक् रीत्या वयं पाठितवत्यः। सर्वेषां कृते छात्राः पक्षात् अहं धन्यवादं समर्पयामि। एवमेव सर्वाः ज्येष्ठाः शिक्षिकाणां कृते अपि कृष्णवेणी भगिनी, शैलजा भगिनी, वत्सला भगिनी सर्वेषां कृते अहं बहु बहु हृत्पूर्वक धन्यवादम् अपि करोमि भगिनी। तदनन्तरं सर्व छात्राः अपि बहु उत्साहेन प्रतिदिनं जायिन् कृतवन्तः। तस्माकमपि अहं धन्यवादः अर्पणं करोमि सर्वेषां पक्षात्। एवमेव वयं सर्वे अग्रे आगामी दिने अपि संस्कृते एव वदामि, संस्कृतं सम्भाषणं कुर्मः इति अहं चिन्तयामि। तदर्थं पुनः एकवारं सर्वेषां बहु बहु धन्यवादः। अद्य उपस्थिता मुख्य अतिथि पूर्णिमा भगिनी अपि बहु सम्यक् अस्माकम् उद्देश्य उक्तवती आसीत्। तस्याः कृते अपि हृत्पूर्वक धन्यवादः। एकनिमिषमेव पूर्णिमा भगिनी तथा बहु व्यस्ता भवति, तथापि अस्माकम् आमन्त्रणम् अङ्गीकृत्य अत्र आगत्य सम्यक् रीत्या बोधितवती। अतः संस्कृतभारती पक्षतः अहं तस्याः बहु बहु धन्यवादान् समर्पयामि। धन्यवादाः। मास्तु भगिनी, धन्यवादः। एकः अवसरः दत्तवन्तः भवन्तः, तद् महान् सन्तोषः। भाग्यशाली अस्मि अहं संस्कृतभारत्याः कार्यं कर्तुं। सर्वे वयं स्म तदेव कटिबद्धाः स्मः इति शैलजा भगिनी वदति खलु, तादृशम् अस्माकम् एतद् तदेव अळलु सेवे इति। वयं तु सर्वे गच्छामः एव। एते तु सर्वे बहु सन्तोषः जातः। विद्यावती भगिन्याः निरूपणशैली अपि बहु सम्यक् अस्ति। धन्यवादाः सर्वेभ्यः। धन्यवादः भगिनी, धन्यवादः। अन्ते शान्तिमन्त्रेण अद्यतन कार्यक्रमं समापयामः। शान्तिमन्त्रं वदति राजेश्वरी। आं भगिनि। हर्षदा भगिनी एकवारं। इदानीं हर्षदा भगिनीम् अस्माकम् उद्देश्य किञ्चित् वाक्यानि वदतु इति अहं निवेदयामि। सर्वेभ्यः नमस्कारः। एकमासपर्यन्तं नित्यसंस्कृतं प्रचलत् आसीत्। अहम् एकवारम् अपि न आगतवती, तदर्थं क्षम्यताम्। अस्तु, सर्वे शिक्षिकाः सम्यक् रीत्या पाठितवत्यः। भवान् छात्राः अपि सर्वे सम्यक् पठितवन्तः इति मन्ये। अस्तु, तथा एव अग्रे पठन्तु। भवन्तः अपि सर्वे पठन्तु, अन्यान् अपि योजयन्तु इति अहं वदामि। अस्तु, धन्यवादः। धन्यवादः भगिनी। अस्माकं आं भगिनी, अस्माकम् अग्रिमे दिने एवमेव संस्कृत पठितुम् आशा दत्तवती भवती। धन्यवादः भगिनी। इदानीं शान्तिमन्त्र वदति राजेश्वरी भगिनी। विद्यावती भगिनी वदनं दर्शयतु। भवती अपि वीडियो आन् करोतु। उत्तमम्। अस्तु अस्तु अस्तु, अग्रे। राजेश्वरी भगिनी। हरि ओम्, हरि ओम्, हरि ओम् सर्वेभ्यः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः सर्वेभ्यः। धन्यवादः भगिनी, धन्यवादः सर्वेभ्यः। सर्वे एकवारं वीडियो आन् कुर्वन्तु सर्वे, कृपया। सर्वान् पश्यामि इति एकम् अस्ति। शैलजा भगिनी। अस्तु,
पूर्णिमा भगिन्याः वार्ताम् अहं श्रुतवती शृण्वती एवं वा? धन्यवादाः भगिनी। सम्यक् वाचिका भवति। उत्तमम्। सर्वं भवन्तः ज्येष्ठानाम् आशीर्वादः एव। अस्तु उत्तमम्। धन्यवादः भगिनी। बहु सम्यक् पाठितवन्तः भगिनी, बहु सम्यक् आसीत्। अस्माकं शिक्षिकाः बहु सम्यक् आनन्देन हास्यं कृत्वा पाठितवन्तः। तदेव तद् गीतमपि सम्यक् गीतवती भगिनी पुत्र्या सह। सत्यं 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 खलु? तद् अहं मध्ये मध्ये का एषा इति तदेव चिन्तनम् आसीत्। बहु सम्यक्। धन्यवादः भगिनी। परिचयकक्षा प्रचलन् अस्ति इदानीं।